अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। ओम प्रथमचरित्रस्य ब्रह्मादिभिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निर्तत्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम् खड्गम् चक्रगदेषु चापपरिधान् स्थूलम् भुजुङ्गीम् शिरः शङ्खम् कन्दसतीम् गणैश्रिनयनाम् सर्वाङ्गभूषाभृताम् नीलाश्मद्युतिवाद्यपाददशकाम् सेवे महाकालिकाम् यामस्वोत्स्वपिते हरौ कमलजो हन्तुम् मधुम् कैटभम् ॐ नमः चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्ण्यसूर्यतनयो यो मनः तक्षते क्रमः निरामयतदुत्पत्तिम् विस्तराद्यदतो मम महामायानुभावेन यथा मन्वन्तराधिपः सबभूवमहाभागस्तावर्णिस्तनयोरवेः स्वारोदिशेऽन्तरे पूर्वम् तैत्रंशतमुद्भवः सुरथो नाम राजा भूत्समत्तेऽक्षितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि वौरसान् बभोवश्चत्रवो भूपाः कोलादिध्वंसिनस्तदा सत्यतैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलादिध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधितोऽभवत् आक्रान्तस्थमहाभागस्तैस्तदा प्रबलादिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशोबलम् चापहृतम् तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यस्य भूपतिः एकाकीहयमारुह्य जगामगहनम् वनम् तत्राश्रममद्राक्षीद्विजवर्यस्य मेधकः स्वचान्तस्वापदाकीर्णम् मुनिशिष्योपशोभितम्
प्रशान्तस्वापदाकीर्णम् मुनिशिष्योपशोभितम् तर्थौ ग्रन्थिर्थकालम् च मुनिना तेन सत्कृतः तर्थौ ग्रन्थिर्थकालम् च मुनिना तेन सत्कृतः इतस्येतस्य वितरम् तस्मिन्मुनिवराश्रमे इतस्येतस्य वितरम् तस्मिन्मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र मम त्वादृष्टचेतनः सोऽचिन्तयत्तदा तत्र मम त्वादृष्टचेतनः मत्पूर्वैःपालितम् पूर्वम् मया हीनम् पुरम् हितत् मत्पूर्वैःपालितम् पूर्वम् मया हीनम् पुरम् हितत् मध्यत्यैश्चैरसद्वृत्तैर्धर्मतः पाल्यते न वा मध्यत्यैश्चैरसद्वृत्तैर्धर्मतः पाल्यते न वा गजाने स प्रधानो मे सूरहस्ती गदामलः गजाने स प्रधानो मे सूरहस्ती गदामलः मम वैरिवशम् जातः काम् भोगानुपलप्स्यते मम वैरिवशम् जातः काम् भोगानुपलप्स्यते ये ममानुगता नित्यम् प्रसादधनभोजनैः ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्त्यम् ध्रुवम् तेऽस्य कुर्वन्त्यन्यमहीभृताम् अनुवृत्त्यम् ध्रुवम् तेऽस्य कुर्वन्त्यन्यमहीभृताम् अतम् यज्ञयकीलैश्चैः कुर्वद्भिः सततम् व्ययम् अतम् यज्ञयकीलैश्चैः कुर्वद्भिः सततम् व्ययम् सञ्चितस्कोऽपि दुःखेन क्षयम् कोशो गमिष्यति सञ्चितस्कोऽपि दुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्शतः तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्शतः सपृष्टस्तेन कस्त्वम् भो हेतुश्चागमनेत्रकः सपृष्टस्तेन कस्त्वम् भो हेतुश्चागमनेत्रकः सशोक इव कस्मात्त्वम् दुर्मणा इव लक्ष्यते सशोक इव कस्मात्त्वम् दुर्मणा इव लक्ष्यते इत्याकर्ण्यवचस्तस्य भूपतेर्प्रणयोदितम् इत्याकर्ण्यवचस्तस्य भूपतेर्प्रणयोदितम् प्रत्युवाच सतम् वैश्य प्रश्रयावनतो नृपम् प्रत्युवाच सतम् वैश्य प्रश्रयावनतो नृपम् वैश्य उवाच वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाम् कुले समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाम् कुले पुत्रदारैर्निरस्तस्य धनलोपादनाधुभिः पुत्रदारैर्निरस्तस्य धनलोपादनाधुभिः विहीनस्य धनैर्दारैः पुत्रैरादाय मे धनम् विहीनस्य धनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तस्याप्तबन्धुभिः वनमभ्यागतो दुःखी निरस्तस्याप्तबन्धुभिः सोऽहम् न वेद्य पुत्राणाम् कुशलाकुशलाभिलाम् सोऽहम् न वेद्य पुत्राणाम् कुशलाकुशलाभिलाम् प्रवृत्तिम् स्वजनानाम् सदाराणाम् चात्र संस्थितः प्रवृत्तिम् स्वजनानाम् सदाराणाम् चात्र संस्थितः किम् नु तेषाम् गृहे क्षेममक्षेमम् किम् नु साम्प्रतम् किम् नु तेषाम् गृहे क्षेममक्षेमम् किम् नु साम्प्रतम् कथम् ते किम् नु सद्वृत्ता दुर्वृत्ताः किम् नु मे सुताः कथम् ते किम् नु सद्वृत्ता दुर्वृत्ताः किम् नु मे सुताः राजोवाच राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रजारादिनिर्धनैः यैर्निरस्तो भवान् लुब्धैः पुत्रजारादिनिर्धनैः केषु किम् भवतः स्नेहमनुबध्नाति मानसम् केषु किम् भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतम् वदः एवमेतद्यथा प्राह भवानस्मद्गतम् वदः किम् करोमि न बध्नाति मम निस्फुरताम् मनः
किं करोमि न बध्नाति मम निस्फुरताम् मनः यैत्तम् त्यज्य पितृस्नेहम् धनलुब्धैर्निरादृतः यैत्तम् त्यज्य पितृस्नेहम् धनलुब्धैर्निरादृतः पतिस्वजनहार्दम् च हार्दिते स्वेव मे मनः पतिस्वजनहार्दम् च हार्दिते स्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते किमेतन्नाभिजानामि जानन्नपि महामते यत्रेव प्रवणम् चित्तम् त्रिपुणेश्वरिवम् भुजो यत्रेव प्रवणम् चित्तम् त्रिपुणेश्वरिवम् भुजो तेषाम् कृते मे निःश्वासो दौर्मनस्यम् च जायते तेषाम् कृते मे निःश्वासो दौर्मनस्यम् च जायते करोमि किम् यन्न मनस्ते स्वप्रीतिषु निःस्फुरम् करोमि किम् यन्न मनस्ते स्वप्रीतिषु निःस्फुरम् मार्कण्डेय उवाच मार्कण्डेय उवाच ततस्तौ सहितौ विक्रतम् मुनिम् समुपस्थितौ ततस्तौ सहितौ विक्रतम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायम् यथार्हम् तेन संविदम् कृत्वा तुतौ यथा न्यायम् यथार्हम् तेन संविदम् उपविष्टौ कथा काश्चित् चक्रतरुवैश्यपार्थिवौ उपविष्टौ कथा काश्चित् चक्रतरुवैश्यपार्थिवौ राजोवाच राजोवाच भगवम् त्वामहम् प्रष्टुमिच्छाम्येकम् वदस्वतते भगवम् त्वामहम् प्रष्टुमिच्छाम्येकम् वदस्वतते दुःखाय यन्मे मनसः स्वचित्ताय सताम् विना दुःखाय यन्मे मनसः स्वचित्ताय सताम् विना मम त्वम् गतराज्यस्य राज्याङ्गे स्वशिरे स्वपि मम त्वम् गतराज्यस्य राज्याङ्गे स्वशिरे स्वपि जानतोऽपि यथाज्ञस्य किमे तन्मुनिषत्तम जानतोऽपि यथाज्ञस्य किमे तन्मुनिषत्तम अयम् च निकृतः पुत्रैर्दारैर्धृत्यैस्तथोज्झितः अयम् च निकृतः पुत्रैर्दारैर्धृत्यैस्तथोज्झितः स्वजनेन कथम् यजकस्ते सुहार्ति तथाप्यति स्वजनेन कथम् यजकस्ते सुहार्ति तथाप्यति एवमेक तथाहम् च स्वावप्यत्यन्तदुःखितौ एवमेक तथाहम् च स्वावप्यत्यन्तदुःखितौ दुष्टदोषेऽपि विषये मम त्वादुष्टमानसौ दुष्टदोषेऽपि विषये मम त्वादुष्टमानसौ सत्यमेतन्महाभागजन्मोहोऽज्ञानिनोरपि सत्यमेतन्महाभागजन्मोहोऽज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ऋषिरुवाच ज्ञानमस्ति नमस्तस्य गन्तोर्विषयगोचरे ज्ञानमस्ति नमस्तस्य गन्तोर्विषयगोचरे विषयश्च महाभागयाति दैवम् पृथक् पृथक् विषयश्च महाभागयाति दैवम् पृथक् पृथक् दिवान्धास्त्राणिनः केचिद्रास्त्रारम्भास्तथा परे दिवान्धास्त्राणिनः केचिद्रात्रारम्भास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनः तुल्यदृष्टयः केचिद्दिवा तथा रात्रौ प्राणिनः तुल्यदृष्टयः यानि नो मनुजा सत्यम् किन्तु तेन हि केवलम् यानि नो मनुजा सत्यम् किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानम् ततन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् ज्ञानम् ततन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् मनुष्याणाम् च यत्तेषाम् तुल्यमन्यत्तथोभयोः मनुष्याणाम् च यत्तेषाम् तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गाच्छावसन्तिषु
ध्याने सति पश्येतान् पतङ्गाद्धावतन् दृशो खडमोक्षादृतान् मोहाच्छेद्यमानानपि क्रुधान् खडमोक्षादृतान् मोहाच्छेद्यमानानपि क्रुधान् मानुषा मनुजव्याघ्रताभिलाषा सुतान् प्रति मानुषा मनुजव्याघ्रताभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किम् न पश्यसि लोभात् प्रत्युपकाराय नन्वेतान् किम् न पश्यसि तथापि ममतावस्ते मोहदत्ते निपातिताः तथापि ममतावस्ते मोहदत्ते निपातिताः महामाया प्रभावेण संलालस्यति कारिणा महामाया प्रभावेण संलालस्यति कारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्नैषातया संलोक्यते जगत् महामाया हरेश्नैषातया संलोक्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृत्य मोहाय महामाया प्रयत्सति बलादाकृत्य मोहाय महामाया प्रयत्सति तया विसृज्यते विश्वम् जगदेतच्चराचरम् तया विसृज्यते विश्वम् जगदेतच्चराचरम् कैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये कैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच राजोवाच भगवन्ता हि सा देवी महामायेति यां भवान् भगवन्ता हि सा देवी महामायेति यां भवान् द्रवीति कथमुत्पन्ना सा कर्मा स्यात्स किं द्विज द्रवीति कथमुत्पन्ना सा कर्मा स्यात्स किं द्विज यत्प्रभावाच सा देवी यत्स्वरूपा यदुद्भवा यत्प्रभावाच सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वम् श्रोतुमिच्छामि त्वत्तो ब्रह्मनिदाम्बर तत्सर्वम् श्रोतुमिच्छामि त्वत्तो ब्रह्मनिदाम्बर ऋषिरुवाच ऋषिरुवाच नित्यैव सा जगन्मूर्तिः कया सर्वमिदम् ततम् नित्यैव सा जगन्मूर्तिः कया सर्वमिदम् ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम् मम तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम् मम देवानाम् कार्यसिद्ध्यर्थमाविर्भवति सा यदा देवानाम् कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्राम् यदा विश्वजगत्येकार्णवीकृते योगनिद्राम् यदा विश्वजगत्येकार्णवीकृते आकीर्यते चमभजत् कल्पाम् ते भगवान् प्रभुः आकीर्यते चमभजत् कल्पाम् ते भगवान् प्रभुः सदा द्वापसुरौ घोरौ विख्यातौ मधुकैतभौ सदा द्वापसुरौ घोरौ विख्यातौ मधुकैतभौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माणमुद्यतौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माणमुद्यतौ तनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः तनाभिकमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तापसुरौ चोग्रौ प्रसुप्तम् च जनार्दनम् दृष्ट्वा तापसुरौ चोग्रौ प्रसुप्तम् च जनार्दनम् सुष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः सुष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः
विबोधनार्थाय हरेर्हरिणे प्रदृतालयाम् विबोधनार्थाय हरेर्हरिणे प्रदृतालयाम् विश्वेश्वरीम् जगद्धात्रीम् स्थितिसंहारकारिणीम् विश्वेश्वरीम् जगद्धात्रीम् स्थितिसंहारकारिणीम् निद्राम् भगवतीम् विष्णोरतुलाम् तेजसः प्रभुः निद्राम् भगवतीम् विष्णोरतुलाम् तेजसः प्रभुः ब्रह्मोवाच ब्रह्मोवाच त्वम् स्वाहा त्वम् स्वधा त्वम् हि वशक्कारस्वरात्मिका त्वम् स्वाहा त्वम् स्वधा त्वम् हि वशक्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वम् देवि जननी परा त्वमेव सन्ध्या सावित्री त्वम् देवि जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैरत्पाल्यते देवि त्वमस्यन्ते च सर्वदा त्वयैरत्पाल्यते देवि त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वम् स्थितिरूपा च पालने विसृष्टौ सृष्टिरूपा त्वम् स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी महामोहा च भवति महादेवी महासुरी प्रकृतित्वम् दसर्वस्य गुणत्रयविभाविनी प्रकृतित्वम् दसर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वम् से त्वमेश्वरी त्वम् हि त्वम् बुद्धिर्बोधलक्षणा त्वम् से त्वमेश्वरी त्वम् हि त्वम् बुद्धिर्बोधलक्षणा लज्जा पुष्टित् तथा पुष्टित् त्वम् शान्तिः शान्तिरेव च लज्जा पुष्टित् तथा पुष्टित् त्वम् शान्तिः शान्तिरेव च खड्गिनी शूलिनी भोरा दजिनी चक्रिणी तथा खड्गिनी शूलिनी भोरा दजिनी चक्रिणी तथा कण्ठिनी चापिनी बाणभुषुण्डी परिघायुभा कण्ठिनी चापिनी बाणभुषुण्डी परिघायुभा सौम्या सौम्यतराशेषसौम्येभ्यस्पति सुन्दरी सौम्या सौम्यतराशेषसौम्येभ्यस्पति सुन्दरी परापराणाम् परमा त्वमेव परमेश्वरी परापराणाम् परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सततद्वाखिलात्मिके यच्च किञ्चित् क्वचिद्वस्तु सततद्वाखिलात्मिके तस्य सर्वस्य या शक्तिस्ता त्वम् किम् श्रूयसे तदा तस्य सर्वस्य या शक्तिस्ता त्वम् किम् श्रूयसे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्ययो जगत् यया त्वया जगत्सृष्टा जगत्पात्यत्ययो जगत् सोऽपि निद्रावशम् नीतः कस्त्वाम् श्रोतुमिहेश्वरः सोऽपि निद्रावशम् नीतः कस्त्वाम् श्रोतुमिहेश्वरः विष्णुशरीरग्रहणमहमीशान एव च विष्णुशरीरग्रहणमहमीशान एव च कारितास्येयतो तत्त्वाम् कर्तोतुम् शक्तिमान् भवेत् कारितास्येयतो तत्त्वाम् कर्तोतुम् शक्तिमान् भवेत् सात्वमित्थम् प्रभावैश्वैरुदारैर्देवि संस्तुता सात्वमित्थम् प्रभावैश्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्चा वसुरौ मधुकैकभौ मोहयैतौ दुराधर्चा वसुरौ मधुकैकभौ प्रबोधम् च जगत्स्वामी नीयतामस्युतो लघु
प्रबोधम च जगत्स्वामी यतामस्युतो न भू गोधश्चक्रियतामस्यहन्तुमेतौ महासुरौ ऋषिरुवाच एवं सुता तदा देवी तामसी तत्र वेधसा विष्णप्रबोधनार्थाय निहन्तुम् मधुनैकभौ नेत्रास्यनादिका बाहुहृदयेभ्यस्तभोरतः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात्ततस्तदृशे ततौ मधुकैकभौ दुरात्मानापतिवीर्यपराक्रमौ क्रोधरक्षे क्षणावस्तुम् ब्रह्माणम् जनितोद्यमौ समुत्थाय ततस्ताभ्याम् वियुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तापस्यतिबलोन्मत्तौ महामायादिमोहितौ उक्तवन्तौ वरोऽस्मत्तो भ्रियतामिति केशवम् श्रीभगवानुवाच भवे रामस्य मे तुष्टौ मम वध्यादुभावपि शिवन्येन वरेणात्र एतावद्धिवृतम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोक्यताभ्याम् गणितो भगवान् कमलेक्षणः आवाम् जहिनयत्रोर्वी सलिलेन परिकृता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता श्रुत्वा चक्रेण वैचिन्ने दघने शिरसीतयोः एवमेधा समुत्पन्ना ब्रह्मणा संस्कृता स्वयम् स्वभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ